अत्र सभायां तिरुवाचकम् अधिकृत्य किञ्चित् भाषितुम् अवसरं प्राप्य आत्मानं धन्यं मन्ये। आयोजकेभ्यः मम कृतज्ञतां निवेदयामि। ग्रामीणभक्तिसाहित्यवाङ्मये माणिक्यवाचकभट्टारकस्य प्राधान्यं सुप्रसिद्धम्। पुराणकथासु उपनिषत् तत्त्वेषु च आधारितं तिरुमुरै ग्रन्थं ग्रामीणवेदं ब्रुवन्ति जनाः। द्वादशानां तिरुमुरै ग्रन्थानां मध्ये अष्टमः ग्रन्थः तिरुवाचकं तिरुकोवैयार् इति नाम्नः शिवभक्तिसारामृतेन आर्द्रः माणिक्यवाचकमुनिना विरचितः। देवाररचयितॄणां त्रयाणामपि मुनीनाम् अर्वाचीनः आसीत् माणिक्यवाचकः इति साम्प्रदायिकः आशयः। तस्य समयः वरगुणपाण्ड्यराजसमकालीन इति विद्वद्भिः मन्यते। माणिक्यवाचकस्य जीवनकथा वादवूरर् पुराणम् इति ग्रन्थे श्रूयते। तस्य जन्म वादवूर् इति ग्रामे मधुरै महानगरस्य दक्षिणप्रान्ते वैदिकब्राह्मणकुले अभवत्। बाल्ये एव तेन सर्वशास्त्रेषु नैपुण्यं सम्पन्नम्। किञ्चित् उन्मुक्तबालभावे एव राजधान्यां पाण्ड्यराजस्य अमात्यत्वं प्राप्तम्। महत्तच तेषाम् ऐश्वर्यं, महती च ख्यातिः। तथापि शिवभक्तिपूर्णहृदयः सदा महादेवस्य सायुज्यम् इच्छुः शिवज्ञानबोधाय व्याकुल आसीत्। कदाचित् दैवात् प्राप्तावसरः राजसेवां राजधानीं च त्यक्त्वा गुरुदीक्षया भिक्षुर्भूत्वा क्षेत्रं क्षेत्रं पर्यटत्। महतीं मधुरां भक्तिरचनाम् अकरोत्। तस्य उक्तीनां माधुर्यं वैशिष्ट्यं च वीक्ष्य गुरोरनुग्रहात् माणिक्यवाचक इति तस्य नामधेयम् अभवत्। एवम् उक्तिः प्रसिद्धा अस्ति यत् माणिक्यवाचकस्य वचनं श्रुत्वा यस्य नरस्य हृदयं न द्रवीभवति न किमपि वचनं श्रुत्वा द्रवीभवितुम् अर्हति इति। तिरुवाचकत्तिर्कुरुगार् ओरुवाचकत्तिर्कुरुगार्। माणिक्यवाचकभट्टारकस्य बाल्यादेव महान् पाण्डित्यम् आसीत्। अतः सर्वेभ्यः दर्शनेभ्यः एव उदाहरणानि निदर्शनानि च उल्लिखितानि दृश्यन्ते। 28 आगमाः मुम्मलम् इति त्रिविधमलानि 5 विधमलानि च उल्लिखितानि। ब्रह्मा विष्णुरुद्रेभ्यः अन्यभूतमहादेवस्य परमात्मनश्च साम्यं तुरीयम् इति स्पष्टतया उल्लिखितम्। मोक्षस्य च स्वरूपं शिवसाम्यं शिवैक्यम् इति वा उल्लिखितम्। एतानि तत्त्वानि शैवसिद्धान्ते विशिष्टरूपेण दृश्यन्ते। तिरुवाचकग्रन्थे वयम् अनेकान् संस्कृतशब्दान् पश्यामः, यतः प्राचीनकाले दक्षिणभारते संस्कृताध्ययनं, भाषाज्ञानं, ग्रन्थरचना च अतीव प्रसिद्धा आसन्। साहित्यविषये एवं दृश्यते। प्रायेण भक्तिरचनासु पौराणिककथासु कथाः दार्शनिकतत्त्वानि च मिश्रिताः भवन्ति। श्रोतॄणां सुखाय च भवत्येव। कालिदासाद् आरभ्य मुत्तुस्वामी दीक्षितपर्यन्तं वयं रचनासु पौराणिकसम्भवानां समीपे एव औपनिषदतत्त्वान्यपि उदाहृतानि पश्यामः। एवमेव तिरुवाचकग्रन्थे अपि। परन्तु एवं वैशिष्ट्यम् अवधेयम्। माणिक्यवाचकभट्टारकस्य कृतिषु स्वहृदये स्फुटा भक्तिः स्वामिनं द्रष्टुम् औत्सुक्यं च प्रकटीक्रियते, न तु अत्र कवित्वम् उद्दिष्टम्। तस्य भक्तिभाव एव पद्यरूपं प्राप्तः। तिरुवाचकं रत्नाकर एव, तथापि इदानीं कानिचन उदाहरणानि पश्यामः। संक्षेपेण वदामि। प्रथमा कृतिः शिवपुराणम् इति। नाम्नः वयं पौराणिककथाम् अवगच्छामः, परन्तु अत्र न पौराणिको विषयः। अस्यां कृतौ शिवभट्टारकस्य अरूपस्य निर्गुणस्य परमात्मस्वरूपतत्त्वानि गीयन्ते। ईश्वरस्य पञ्चकृतीः पतिपशुपाशभावं च अनेकशः उक्तम्। आगमा अपि महादेवस्य स्वरूपमेव इत्युक्तम्। अत्र अनेकान् संस्कृतशब्दान् अपि पश्यामः। सर्वदा संस्कृतं द्रामिळं च सहैव आस्ताम् इत्युच्यते। महादेवस्य नेत्रमेकं द्रामिळं, नेत्रमेकं च संस्कृतम् इति द्राविडदेशे सुभाषितम् अस्ति। कोयिल् मूत्तपदिगम् इति कृतौ साङ्ख्यदर्शने प्रसिद्धः सत्कार्यवादः परामृश्यते।
सर्वं जगत् स्वामिनः विकार एव इति। सृष्टेः पूर्वं यदा पञ्चकृत्यः न आरब्धाः तदा शिवस्य शक्तिरपि तस्मिन् एव अन्तर्लीना आसीत् इति शिवशक्तिसाम्यम् उच्यते शैवसिद्धान्ते। शिल्पकलायाम् अर्धनारीश्वररूपेण पूज्यते च। एतदपि अस्यां कृतौ उद्धृतम्। पोट्री तिरुअहवल् इति कृतौ आदिशंकर भगवत्पादानाम् अपि मतं मायावाद इति उद्धृतम् अस्ति। यदा सर्वेपि दार्शनिकाः विवादग्रस्ताः आसन् मायावादः सर्वान् जित्वा चण्डमारुत इव अवहत् इति। अत्र वयं पश्यामः समयवादी मायावाद चण्डमारुतम् इत्यादि शब्दान् पश्यामः। इदानीं समयस्य दुर्लभत्वात् अचिरेण विरमामि। तिरुवाचकग्रन्थस्य श्रवणमाधुर्यं किञ्चित् अनुभवामः। मया 2 गीते संक्षेपेण आयोजिते, ते प्रस्तौमि, प्रत्येकं च निमिषैकपर्यन्तम्। प्रथमं श्रावयतु कृपया। काचन रचनाः जनपदगीतानुसारेण रचिताः अपि अस्तु तावत् द्वितीयं जनपदगीतानुसारेण रचितम् अस्ति पोर्चुण्णम् इति। तत्